श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं पंचसप्ततितमः सर्गः। रामदाशरथे वीर वीर्यं ते श्रूयतेऽद्भुतं धनुषो भेदनं चैव निखिलेन मया श्रुतं तदद्भुतम् अचिन्त्यं च भेदनं धनुषस्तथा तच्छ्रुत्वाहम् अनुप्राप्तो धनुर्गृह्या परं शुभम् तत्इदं घोरसङ्काशं जामदग्न्यं महद्धनुः पूरयस्व शरेणैव स्वबलं दर्शयस्व च तदहं ते बलं दृष्ट्वा धनुषोऽप्यस्य पूरणे द्वन्द्वयुद्धं प्रदास्यामि वीर्यश्लाघ्यमहं तव। तस्य तद्वचनं श्रुत्वा राजा दशरथस्तदा विषण्णवदनो दीनः प्राञ्जलिर्वाक्यमब्रवीत् क्षत्ररोषात् प्रशान्तस्त्वं ब्राह्मणश्च महातपाः बालानां मम पुत्राणाम् अभयं दातुमर्हसि भार्गवाणां कुले जातः स्वाध्याय व्रतशालिनां सहस्राक्षे प्रतिज्ञाय शस्त्रं प्रक्षिप्तवानसि स त्वं धर्मपरो भूत्वा कश्यपाय वसुन्धरां दत्त्वा वनम् उपागम्य महेन्द्रकृतकेतनः मम सर्वविनाशाय सम्प्राप्तस्त्वं महामुने न चैकस्मिन् हते रामे सर्वे जीवामहे वयम् ब्रुवत्येयं दशरथे जामदग्न्यः प्रतापवान् अनादृत्य तु तद्वाक्यं राममेवाभ्यभाषत। इमे द्वे धनुषी श्रेष्ठे दिव्ये लोकाभिपूजिते दृढे बलवती मुख्ये सुकृते विश्वकर्मणा अनुसृष्टं सुरैरेकं त्र्यम्बकाय युयुत्सवे त्रिपुरघनं नरश्रेष्ठ भगनं काकुत्स्थयत्वया इदं द्वितीयं दुर्धर्षं विष्णोर्दत्तं सुरोत्तमैः तदिदं वैष्णवं राम धनुः परपुरञ्जयं समानसारं काकुत्स्थ रौद्रेण धनुषात्विदम् तदा तु देवताः सर्वाः पृच्छन्ति स्म पितामहम् शितिकण्ठस्य विष्णोश्च बलाबलनिरीक्षया अभिप्रायं तु विज्ञाय देवतानां पितामहः विरोधं जनयामास तयोः सत्यवतां वरः विरोधे तु महद्युद्धम् अभवत् रोमहर्षणम् शितिकण्ठस्य विष्णोश्च परस्पर जयैषिणोः तदा तु जृम्भितं शैवं धनुर्भीम पराक्रमम् हुङ्कारेण महादेवः स्तम्भितोऽथ त्रिलोचनः देवैस्तदा समागम्य सर्षिसङ्घः सचारिणैः याचितौ प्रशमं तत्र जग्मतुस्तौ सुरोत्तमौ जृम्भितं तद्धनुर्दृष्ट्वा
शैवं विष्णुपराक्रमैः अधिकं मेनिरे विष्णुं देवाः सर्षिगणास्तथा धनुरुद्रस्तु संक्रुद्धो विदेहेषु महायशाः देवरातस्य राजर्षेर्ददौ हस्ते ससायकम् इदं च वैष्णवं राम धनुः परपुरञ्जयम् ऋचिके भार्गवे प्रादात् विष्णुः सन्यासमुत्तमम् ऋचिकस्तु महातेजाः पुत्रस्या प्रतिकर्मणः पितुर्मम ददौ दिव्यं जमदग्नेर्महात्मनः न्यस्तशस्त्रे पितरिमे तपोबलसमन्विते अर्जुनो विदधे मृत्युं प्राकृतां बुद्धिमास्थितः वधं प्रतिरूपं तु पितुः श्रुत्वा सुदारुणम् क्षत्रमुत्सादयं रोषाज्जातं जातमनेकशः पृथिवीं चाखिलां प्राप्य कश्यपाय महात्मने यज्ञस्यान्ते ददं राम दक्षिणां पुण्यकर्मणे दत्त्वा महेन्द्रनिलयः तपोबलसमन्वितः श्रुत्वा तु धनुषो भेदं ततोऽहं द्रुतमागतः तदेवं वैष्णवं राम पितृपैतामहं महत् क्षत्रधर्मं पुरस्कृत्य गृह्णीष्व धनुरुत्तमम् योजयस्व धनुः श्रेष्ठे शरं परपुरञ्जयम् यदि शक्तोऽसि काकुत्स्थ द्वन्द्वं दास्यामि ते ततः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पंचसप्ततितमः सर्गः।